विषयः व्याख्यातः तदनन्तरं विषय विपूर्वकं शय इति धातोः संशय एव अर्थः भवति। संशयः विषयः संशयः संशय एव विषयः भवति, अन्यत् किमपि वा। येषां नैयायिकानाम् अधिकरणे ब्रह्मविचारार्हं भवति न वा इति संशयः सन्देहः वा। तदर्थमियं चिन्ता ब्रह्म विषयत्वयोग्यं सप्रयोजनज्ञानं च न वा इति। तदर्थमियं चिन्ता अहमित्यनुभूयमानो जीव एव ब्रह्म उत तस्यैव संसारदशायाम् अप्रकाशमानं कर्तृत्व भोक्तृत्वादि प्रपञ्चरहितं निर्विशेषं रूपान्तरम् अथवा ततो अन्यदिति। यदि जीवादन्यत् तदापि ब्रह्म परिच्छेद्यं विना न वेत्ति। तदा जीव एव ब्रह्म यदा जीव एव ब्रह्म तदा तस्य अहमनुभव सिद्धत्वात् न विषयत्वयोग्यता। यदि तस्य निर्विशेषं रूपान्तरं ब्रह्म यदि वा जीवाद अन्यत् अप्यपरिच्छेदम् अपरिच्छेद्यं तथा तस्य अशक्य प्रतिपादनत्वात् न विषयत्वयोग्यताम्। पक्षत्रयेपि न तस्य सप्रयोजनज्ञानता इति अत्र ब्रह्मविचारारः भवति न वा इत्यस्य विचार्यत्वम् इत्यस्य पूर्वपक्षः त्रिविधः भवति। अत्र प्रथमः सप्रयोजनज्ञानं न वा इति, द्वितीयः यदि जीव एव ब्रह्म तस्य संसारदशायामपि निर्विशेषं रूपान्तरम् अथवा ततो अन्यदिति। द्वितीयः यदि जीवादन्यत् तथापि ब्रह्म परिच्छेद्यं न वा इति। यदा जीव एव ब्रह्म तदा तस्याहम् अनुभवसिद्धत्वात् न विषयत्वयोग्यता। द्वितीयः यदि तस्य निर्विशेषं रूपान्तरं ब्रह्म यदि वा जीवाद अन्यद् अपि अपरिच्छेद्यं तदा तस्य अशक्य प्रतिपादनत्वात् न विषयत्वयोग्यता। एवं पक्षत्रयेपि न तस्य सप्रयोजन ज्ञानता। अहमनुभवे शब्दात् कथंचित् निर्विशेष रूप परिज्ञाने गोचर ज्ञाने जीवान्य ब्रह्म गोचर ज्ञाने सति अपि संसार निवृत्ति पूर्वक नित्यफल प्राप्तेरदर्शनात् अनादि संसारस्य दुरपहनवत्वात् च यदा ब्रह्मणो न विषयता अर्हत्व सप्रयोजन ज्ञानत्वे तदा न तस्य विचारार्हता। यदि अनादि संसारस्य दुरपहनवात् तत्व यदि संसारस्य निवृत्ति न भवति तस्य संसार निवृत्ति पूर्वक नित्यफल प्राप्तेरदर्शनात् एवं सति अपि यदि तत्संस्थो अमृतत्वमेति यद्वा तन्निष्ठस्य मोक्षोपदेशात् तन्निष्ठस्य अमृतत्वोपदेशात् अमृतत्वं ही नाम सर्वानर्थ निवृत्ति परमानंद प्राप्ति। तद अनादि संसारस्य दुरपहनवत्वात् तत्र संसारस्य निवृत्तिः कथमपि न संभवति। यदा ब्रह्मणो न विषयार्हत्वा सप्रयोजन ज्ञानत्वे तदा न तस्य विचारार्हता। यदि ब्रह्मणः ज्ञानेन संसारस्य निवृत्तिर्न भवति अनादित्वात् तर्हि ब्रह्मविचारः किमर्थम् आरब्धव्यम् किमर्थं स्यात्। यदा न तस्य विचारार्हता तदा उदाहृतं वाक्यम् उक्तमर्थं विधातुं न शक्नोति। यदा न शक्नोति तदा विचारस्य अकर्तव्यत्वात् तदर्थमिदं शास्त्रं नारम्भणीयम्। यतो हि संपूर्णं शास्त्रं ब्रह्मविचारपरः। यदि ब्रह्म विचारस्य कर्तव्यता न सिद्ध्यति तर्हि शास्त्रारम्भः वैयर्थ्यम् इति पूर्वपक्षे फलफलीभावः। एतावता पूर्वपक्षः। यदा जीवादन्यत् ब्रह्म परिच्छेद्यं सप्रयोजनता ज्ञानं तदा
विषयप्रयोजनवत्वेन ब्रह्मविचारस्य कर्तव्यत्वात् तदर्थमिदं शास्त्रम् आरम्भणीयम् इति सिद्धान्ते फलफलीभावः। पूर्वपक्षे फलफलीभावः यतो हि संसारादिसंसारस्य निवृत्तिर्न भवति ब्रह्मविचारेणापि। तत्र ब्रह्मविचारः तत्र ब्रह्मविचारे संसार निवृत्ति रूप और परमानंद प्राप्ति मोक्ष इति फलस्य ब्रह्मविचारे फलफलीभावः न भवति। पूर्वपक्षे फलफलीभावः एवं प्रतिपादितः। सिद्धान्ते फलफलीभावः यदा जीवाद अन्यत् ब्रह्म परिच्छेद्यं च सप्रयोजनं ज्ञानं च तदा विषय प्रयोजनवत्वेन ब्रह्मविचारस्य कर्तव्यत्वात् तदर्थमिदं शास्त्रम् आरम्भणीयम् इति सिद्धान्ते फलफलीविभावः। क्यों दिवाकर जी, भवतां पुरतः ग्रन्थः वर्तते न वा? ग्रन्थः तु नास्ति, PDF मोबाइल मध्ये अस्ति, परन्तु अस्य अनेन सह तस्य सञ्चालनं न जानामि। अच्छा अच्छा अच्छा, ओहो, ये ग्रन्थः हस्ते नैव अस्य अर्थः लगति, यतो हि बहु पंक्तयः क्लिष्टाः अस्ति, विस्तीर्णाः सन्ति, क्लिष्टाः सन्ति। जी। सिद्धान्ते तत्र पूर्वपक्षे फलफलीभावः उक्त्वा इदानीं सिद्धान्ते फलफलीभावः प्रतिपादितः। सिद्धान्ते ब्रह्मविचारस्य कर्तव्यत्वात् तदर्थमिदं शास्त्रम् आरम्भणीयम्। तो तद् शास्त्रारम्भस्य फलं भवति जीवादन्यत्र ब्रह्म परिच्छेद्यं तत् च सप्रयोजनज्ञानं ब्रह्मविचारस्य फलम्। अतएव ब्रह्मविचारः ब्रह्मविचारस्य कर्तव्यत्वात् शास्त्रारम्भः समीचीनम् इति सिद्धान्ते। एवं संशयपरम्परा उपलक्षणत्वेन मध्यगतसंशयो भाष्ये दर्शितः। अतएव सिद्धान्तोपक्रमभाष्ये सर्वथा समारम्भणीयमिदं शास्त्रम् इति प्राथमिक संशयैककोटि विषया सिद्धांत प्रतिज्ञा दर्शयिष्यते। सिद्धांतोपक्रम भाष्ये शास्त्रारंभः और किं ब्रह्मविचारः, ब्रह्मविचारस्य साफल्यात् शास्त्रारंभः समीचीनम् इति साधितं। तत्र प्राथमिक संशयैककोटि विषया सिद्धांत प्रतिज्ञा दर्शयति। प्रथम संशयः आसीत् किं ब्रह्म विचारार्हः भवति न वा, पूर्वपक्षः ब्रह्मविचारयोग्यं न भवति। तत्र सन्देहाभावात्, एकः पक्षः सन्देहाभावात् विचारः न भवति, यतोहि ब्रह्मणः श्रुतिवाक्येभ्यः साक्षात् यत् प्रोक्तम् अयमात्मा इत्यादिभिः तत्र विचारः तत्र नास्ति। विचारस्य यूपाहवनीयादिवत् तत् अस्माकं भाष्ये विलिखितम्। महावाक्यानां तत्त्वम् इत्यादि पदानाम् अत्युत्तम अधिकारी विषये तत्र कश्चित् शास्त्रीयेणैव महावाक्येन समूलस्य तस्य निवृत्तेः। तो तत्त्वम् इत्यादि पदार्थानां कथम् उत्तमाधिकारिणां प्रति शास्त्रवचनैनैव भवति। यूपाहवनीयादिवत्, आदित्यो यूपः आस्यमाहवनीयम् इत्यादिवत् केवलं श्रुतिबलात् एव वेदे लिखितम्, अतएव तस्य यथावत् तस्य ग्रहणं भवति उत्तमाधिकारी। तो तत्र संदेहस्य अवसरः नास्ति। तत्र संदेहाभावः प्रथमः पक्षः, प्राथमिक संशयः। ननु उदाहरित विषयवाक्य सामर्थ्यात् ब्रह्मणो विचारार्हत्वमेव सिद्ध्यते। कथं पूर्वपक्ष इत्याशंक्याः, पूर्वपक्षस्तु ब्रह्मविचार योग्यं न भवति संदेहाभावात्। अत्र संदेहात् च फलाभावात् अत्र विचारस्य विचारे प्रवर्तकत्वं प्रवृत्तिनिमित्ति हेतुः भवति एकः संदेहः, द्वितीयः फलः। तो संदेहः तत्र भवति संदेहाभावात्। संदेहाभावे विचारार्हत्वं नास्ति और फलस्यापि तत्र प्रथमः संदेहः भवति
तत्र सन्देहः नास्ति। सन्देहाभावात् ब्रह्म ब्रह्म विचारयोग्यं न भवति। अयमात्मा ब्रह्म इति श्रुत्या जीव एव ब्रह्म इत्यवगमात् तस्य च अहम् अनुभवसिद्धत्वात् इति भावः। श्रुतिर्जीवस्य अहम अनुभव सिद्धेन कर्तृत्व भोक्तृत्वादि अनेकानर्थभ्रात कलुषितेन रूपेण ब्रह्म भावं न प्रतिपादयति। ननु सा श्रुतिः नित्यशुद्धत्वादि रूप ब्रह्म शब्दार्थानुगम विरोधात् किंतु कर्तृत्वादि कल्पिताकार रहितेन निर्विशेष चैतन्य रूपेण तत्तु संसार दशायाम् आवृतं न प्रकाशत इति तत्र संदेहो घटत इत्याशयेन पृच्छति कथम् इति। तथा कुतोत्र संदेह कलंक प्रसंगः, कुतोत्र संदेह कलंक प्रसंगः। उत्तरम् आह अयमात्मेति अयमाशयः अयमात्मा ब्रह्म इति श्रुतिः जीवस्य यावद् रूपम् अहमनुभवे प्रकाशते तावद् युक्तमेव तमिदं अंशेन परिगृह्य ब्रह्मेत्युपदिशति। तस्मिन् ब्रह्म शब्दस्य अर्थः साकल्येन न संभवति चेति यावत् संभवति तावन्तमेव देहे ब्राह्मणत्वादि रूपम् अर्थम् अविदधत् तत्र वर्तिष्यते परमैश्वर्यवाची इंद्रशब्द इव संकुचितम् ऐश्वर्यम् अविदधत् आखंडले। तो तस्मिन् ब्रह्मणि ब्रह्म शब्दस्य अर्थ साकल्येन न संभवति। ये पूर्व पक्षः। न संभवति चेति यावान् संभवति तावन्तमेव देहे ब्राह्मणत्वादि रूपम् अर्थम् अविदधत् तत्र वर्तिष्यते परमेश्वर्यवाची शब्द इंद्र शब्द इव संकुचितम् ऐश्वर्यम् अविदधत् आखंडले। आखंडलम कस्मिंश्चित् अंशविशेषे न च ब्रह्म शब्द स्वारस्यानुरोधाद् इदं शब्दस्य प्रसिद्धार्थपरत्वं हातव्यम्। प्रथमचरमश्रुतयोः प्रथमश्रुतस्य यैव अनुरोध्यत्वात्। अतएव मुष्टिलोपात् तु संख्यालोपात् गुणत्वात् स्यादिति जैमिनिः दाशमिकाधिकरणे बार्हस्पत्यो नैवारः दशशरावश्चरुरिति विहितायाम् इष्टौ चतुरो मुष्टिर्निवपति इति प्रकृतौ निर्वापांगत्वेन विहितयोः चतुस्संख्या मुष्टिद्रव्ययोः अतिदेशप्राप्तयोः चतुर्मुष्टिभिः 17 शराव परिमाणस्य चरोः संपादयितुम् अशक्यत्वेन आवश्यम् अन्यतरस्मिन् बाधितव्ये प्रथमश्रुतसंख्यानुग्रहाय मुष्टिबाधो अंगीकृतः। न च ध्यायतीव लीलायतीव इत्यादि श्रुतिभिर्जीवे कर्तृत्वादेर अपारमार्थिकत्व प्रतिपादनाद् वस्तुतो निर्विशेषमेव जीवस्वरूपं तदेव च ब्रह्म प्रतिपाद्यत इति वाच्यम्। तो इवकारेण यत् ब्रह्मदृष्टिरुत्कर्षात् इत्यस्यत्र समन्वयः अपेक्षते। तत्र जीवस्य एव कर्तृत्वादेः अपरमार्थिकत्व प्रतिपादनाद् वस्तुतो निर्विशेषम् एव जीवस्वरूपं तदेव च ब्रह्म प्रतिपाद्यत इति न वाच्यं। करोमि भुञ्ज इत्यादि प्रत्यक्ष विरुद्धानां तासां श्रुतीनां जीवस्य कर्माद्यधीन कर्तृत्वादिमत्तया तत्पारतन्त्र्यमात्र परत्वात् निर्विशेषं ब्रह्मस्वरूपं जीव इति पक्षम् अभ्युपेत्य अपि तस्य विषयत्वासंभवम् आह किंच परिच्छिन्न किंच विचारस्य फलं हि तद्विषय ज्ञानं ज्ञानं च ज्ञेयपरिच्छेदः विचार वेदांत विचारजन्यं ज्ञानं ब्रह्म परिच्छिन्नति न वा। ये किंच इति ये कुतस्मात् वर्तते किंच परिच्छिन्नति न वा।
इदमित्थम् इति प्रकार विशेष विशिष्टतया विषयीकरोति न वा इत्यर्थः परिच्छेदेति ज्ञानं च ज्ञेयपरिच्छेदः परिच्छेद्यते अनेन इति परिच्छेदो विशेषरूपेण विशेषः तथा च निर्विशेषत्व भंगप्रसंग इत्यर्थः यथावदिति आकाशस्थल्लिंगादिति अधिकरणेषु आकाशो ब्रह्म जगत्कारणत्वादित्यादि अनुमान प्रभव निर्णये ब्रह्मणः आकाशादिपदोक्त ब्रह्मत्व रूप साध्य विशिष्टतया जगत्कारणत्वादि रूप हेतु विशिष्टतया च विषयतया न स्यात् इत्यर्थः किं बहुना शब्देनापि ब्रह्म विषयं ज्ञानं न स्यात् घट ए पूर्वपक्षे अत्र ब्रह्मणः विचारयोग्यत्वम् एतावता साध्यते विचार अयोग्यता ब्रह्म विचार योग्यम न भवति प्रथमे पक्षे संदेहाभावात् संदेहाभावात् कथम द्वितीये विचारस्य फलं तद विषय ज्ञानम विचारस्य विचार योग्यम फल संदेहाभ्याम इति सिद्धान्ते प्रोक्तम ब्रह्मणः विचार्यत्वं ब्रह्मणः विचारात् संदेहस्य निवृत्तिर्भवति और अमृतत्व इत्यादि फलानां प्राप्तिर्भवति तो अत्र फलत्वं आशंकितम् और संदेहाभावः आशंकितम् किन्तु अत्र संदेहाभावः तत्र सिद्धान्ते पूर्वपक्षस्तु वर्तते किन्तु अस्मिन् समर्पकत्वेनैव ये स्थापितं तत्र संदेहभावात् कथं तत्र अयमात्मा इत्यादि श्रुतिः उदाहृतम् परिच्छिन्नत्वं ज्ञानं ज्ञेयपरिच्छेदः वेदांत विचारजन्यं ज्ञानं ब्रह्म परिच्छिन्नति न वा यदि परिच्छिन्नति तदा तस्य परिच्छेदातीतत्व भंग प्रसंगः यदि न परिच्छिन्नति ब्रह्म तदा यथावत् न प्रकाशेत इदानीं ज्ञेय तत्र परिच्छिन्न विचारस्य फलं तद् विषयं ज्ञानं भवति ज्ञेयपरिच्छेदः यदि ज्ञेयपरिच्छेदः तदनन्तरं परिच्छेदातीतत्वभंगः नाम ज्ञाने ब्रह्मणि परिच्छेदाभावात् तो परिच्छेदातीतत्वं ब्रह्मणः न सिद्ध्यति यदि न परिच्छिन्नति ब्रह्म तदा यथावत् तस्य प्रकाशनं न भविष्यति यतो हि ज्ञेयम् अपरिच्छिद्य ज्ञानं न सिद्ध्यति अत्र किं बहुना शब्देनापि ब्रह्म विषयं ज्ञानं न स्यात् शब्देनापि ब्रह्म ज्ञानं न भवति घटादिज्ञानस्य सप्रकारकत्व नियम दर्शनात् इत्याह अयम् इति हि इति तत्पक्षेपि तस्य विषयत्वा संभवपरो यं किंच इत्यादि तस्मात् जीवस्य निर्विशेषत्वे तस्य शब्देनापि प्रतिपादना संभवात् अयमात्मा ब्रह्म इति श्रुत्या सविशेषमेव जीवरूपं ब्रह्मतया प्रतिपाद्यत इति तस्य अहम अनुभवसिद्धस्य न विचारशास्त्र विषयता इति प्रागुक्तमेव स्थितम् तो अनुभवसिद्धस्य ब्रह्मणः विचारशास्त्र विषयता नास्ति इति सिद्धान्तितं पूर्वपक्षेण न चैवमव्यन्नं ब्रह्म इत्यादिरपि श्रवणात्मिकं श्रवणात् किमन्नादिकं मुमुक्षुवेद्यत्वाभिमतं ब्रह्म जीवो वा इति संदेह एव स्यात् न निश्चयः तो अन्नं ब्रह्म व्यजानात् इत्यादि वा प्राणं ब्रह्म और मन इत्यादि मन विज्ञान आनंद इत्यादि रीत्या तत्र श्रवणात् किम अन्नादिकं मुमुक्षु वैद्यत्वाभिमतं ब्रह्म जीवो वा इति संदेह एव स्यात् न निश्चयः तो श्रुतिवाक्य श्रवणेन अपि शब्दभिरपि ब्रह्मणः अग्रे द्वितीयं तत्र स्थापयति किं प्रोक्तं तस्मात् ब्रह्म विषयं किं बहुना शब्देनापि ब्रह्म विषयं ज्ञानं न भवति कथं न भवति इत्यस्य उपोद्बलकत्वेन श्रुतयः युक्तिः वा प्रस्तूयते तपसा चीयते ब्रह्म ततो अन्नम विजायत इत्यादि श्रुतिषु ब्रह्मणो अन्नादिभ्यो भेदश्रवणात् अन्नादिकं ब्रह्म न भवति इति चेत् यात्मनि तिष्ठन्
इत्यादि श्रुतिषु तस्य जीवादपि भेदश्रवणात् सोऽपि ब्रह्म न स्यात् इति वाच्यम्। प्रतिवेदान्तं तत्त्वमसि अहमस्मि अयमात्मा ब्रह्म प्रज्ञानं ब्रह्म इत्यादि जीव ब्रह्म भेदवाक्यानां षड्विध तात्पर्यलिङ्गोपेततया अन्नादिश्रुतिभ्यो जीव ब्रह्म भेदश्रुतिभ्यः बलवत्वा अवधारणेन जीव एव ब्रह्म इति ततो निश्चय संभवात् इति भावः। उत्तरपक्ष भेदश्रवण विशेषाद अन्नादिभ्य इव जीवादपि भिन्नं ब्रह्माभ्युपगम्यते चेत् तस्य विषयत्वा संभवेपि किंच इत्यादि ग्रंथेन दर्शनीयः। तस्मिन् पक्षे तु इत्थमर्थः यदि भेदश्रवणात् ब्रह्मजीववर्गात् अन्यत् तत्कारणत्व नियन्त्रित्वादि गुणकम् अभ्युपगन्तव्यं तदा तदपरिच्छेद्यम् इति अपि अभ्युपगन्तव्यम्। यदि ब्रह्मजीववर्गात् अन्यत् तत्कारणत्व तन्नियन्त्रित्वादि गुणकम् अभ्युपगन्तव्यं तदा तदपरिच्छेद्यम् इति अपि अभ्युपगन्तव्यम्। को अद्धा वेद कह्य प्रोवाचत् प्रावोचत् कुतो आजाता कुत इयं विसृष्टिः इत्युपक्रम्य अस्याध्यक्षः परमे व्योमन् सोऽङ्गवेद इति यदि वा न वेद इति श्रवणात् यतो वाचो निवर्तन्ते अप्राप्य मनसा सह यद्वाचानभ्युदितं येन वागभ्युद्यते येन मनसा न मनुते इत्यादिवत् इत्यादि श्रवणात् एवं च विचारजन्यं ज्ञानं ब्रह्म यथा भावात् परिच्छिद्य गृह्णाति चेत् तस्य अपरिच्छेद्यात्वभंग प्रसंगः। एवं च विचारजन्यं ज्ञानं ब्रह्म यथावत् परिच्छिद्य गृह्णाति चेत् तस्य ब्रह्मणः अपरिच्छेद्यत्वभंग प्रसंगः। न चेदयम् इति गृह्यमाणः स्वतः आलोकमध्यवर्ती घटवत् यथावत् न प्रकाशत इति मोक्षजनकत्वाभिमतं ब्रह्मज्ञानं न समर्थितं स्यात्। यदि एवं नहीं तो यथा भामतीकारेण प्रोक्तं न चेद अयम् इति गृह्यमाण स्वतः आलोकमध्यवर्ती मध्याह्न स्फीतालोक मध्यवर्ती मध्याह्न मार्तंड स्फीतालोक मध्यवर्ती घटवत् अत्यंत स्फुटः आत्मा तो तद्वत् न चेद इयं गृह्यमाणः स्वतः आलोक मध्यवर्ती घटवत् यथावत् न प्रकाशत इति मोक्षजनकत्वाभिमतं ब्रह्मज्ञानं न समर्थितं स्यात्। अर्थात प्रकाशत एव अतएव मोक्षजनकत्वाभिमतं ब्रह्मज्ञानं समर्थितम्। भक्त्या माम अभिजानाति यावन्यश्चास्मि तत्त्वतः ततो माम तत्त्वतो ज्ञात्वा विशति तदनन्तरम् इति यावद् ब्रह्मज्ञानस्यैव मोक्षजनकत्वाभ्युपगमात् इति। ये किंचित किम् अस्य आशयः हृदयङ्गमः भवति न वा? भवति स्वामीचरण किंचित जायते अभिप्रायः ज्ञायते। एवं निर्विशेष जीव ब्रह्म पक्षे जीव अन्य ब्रह्म पक्षे च तदज्ञान संभवो दोष उक्तः। यह दोषः मोक्षजनकत्वाभ्युपगमः तु साधितम्। किन्तु एवं निर्विशेष जीव ब्रह्म पक्षे जीवान्य ब्रह्म पक्षे तदज्ञान संभवो दोष उक्तः। ये दोषः ज्ञान विषय युक्ति ज्ञानं नाम ज्ञेय परिच्छेद्यत्वम्। परिच्छिन्नः ब्रह्म तत्र परिच्छेदातीतत्वभंग प्रसंगः परिच्छेदातीतत्वभंग प्रसंगः। और यदि ज्ञान परिच्छिन्नं ब्रह्मणः अभ्युपगति स्यात् चेत् तत्तु भिन्नं कस्यचित् अभ्युपगतिर्भविष्यति। न तदिदानीं पश्यामः। अतो ज्ञायते न प्रसिद्ध जीवरूपस्य निर्विशेष जीवरूपस्य वा तदन्यस्य वा ब्रह्मणः परिज्ञानात् किंचित् प्रयोजनम् अस्ति। तद एतद् आपस्तम्भेन अप्युक्तं बुद्धे चेत् क्षेम प्रापणमिहैव न दुःखम् उपलभेत इति इदानीन्तन ब्रह्मज्ञान मात्रात् न प्रयोजनं किन्तु श्रवणमननानन्तरम् उपासनाजन्य साक्षात्कारात् इत्यभ्युपगमेपि प्रयोजना संभवात् अनादिसिद्ध। प्रथमः ब्रह्मस्य ब्रह्मविचारः न ब्रह्मविचारम् अर्हति ब्रह्मविचारा योग्यं न भवति इत्यस्य प्रथमः शंका उपस्थापिता। तस्याः समाधानं च कृतं। द्वितीयं भवति ब्रह्मणः ब्रह्मज्ञानेन
तस्य आदौ सन्देहपक्षः निवारितः, द्वितीयः फलपक्षः निवारितः। तो एतावता पूर्वपक्षरीत्या ब्रह्मविचारः न भवति, विचारार्हः न भवति ब्रह्म, एतावता साधितम्। अस्य अग्रे श्वः अध्येष्यामः। तो अनादि सिद्ध संसाराय दुरपन्नवादित्येवं प्राप्ते ब्रूमः सर्वदा समारंभणीयं शास्त्रं ब्रह्मणः संदिग्धतया विषयत्व संभवात्। यतो हि ब्रह्म विषये संदेहः भवति, सर्वो जनः जानानोऽपि इदंकारास्पदेभ्यः विलक्षणः स्वात्मानं जानाति दुःखं चानुभवति, यतो हि सम्यग्तया न जानाति। यस्मिन् अंशतः जानाति अंशतः न जानाति तेनैव विभ्रमः जायते, विभ्रमश्च संदेहः तस्य निवृत्तिः सर्वथा युक्तियुक्तं, यतो हि निवृत्तिः अपेक्षते, निवृत्तिः सर्वदा स्यात्, अतएव शास्त्रारम्भः सर्वथा श्लिष्टतरः समीचीनम्। इदानीं मालिनी विजयम्। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं पटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यष्टचतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरुर्मण्डलम्। तथा ही श्रीमता स्तोत्रे भट्टनारायणेन तत् नमस्ते भवसंभ्रांत भ्रांतिमुद्भाव्य भिन्दते निर्द्वन्द्वमिति निर्द्वैतं प्रकटीक्रियते पदम्। तो ये श्रीमान स्तोत्रे भट्टनारायणः लिखति भवसंभ्रांत भ्रांतिम उद्भाव्य, भवसंभ्रांतेषु भ्रांतिम उद्भाव्य, भ्रांतिम आधाय तस्य भेदनकर्त्रे नमः निर्द्वन्द्वमिति निर्द्वैतं, द्वन्द्वरहितम् अर्थात द्वन्द्वः अत्र सद्वितीयत्वादि राहित्यम् अर्थे भवति। निर्द्वन्द्वम् इति निर्द्वैतं प्रकटीक्रियते पदम्। उद्भाव्यन्ते भ्रमाश्चेति चकारोत्राद्भुतावः यह चाद्वैतमेवेति पुरतः प्रतनिष्यते। तो भ्रमः उद्भाव्यते इति चकार उत, ये भ्रमः यत् माया तत्वं भवति, शुद्ध विद्यायाः अनन्तरं माया तत्वं भवति, तत्र भ्रमः एभ्यः अपि स्वीक्रियते। तो भ्रमम् उद्भाव्य तस्य तं निराकरोति, तादृशाय नमो नमः। ज्ञानानन्दं च निर्द्वन्द्वं देववृत्वा विवृण्वते। अच्छा, ये अस्य प्रसक्तानुस्तव चिन्तामणि इत्यस्मात् उदाहृतं, तस्य च व्याख्या कोष्ठके कृतम्। उद्भाव्यन्ते भ्रमाश्चेति चकारौ त्राद्भुतावः, अत्र चकारः उद्भाव्यन्ते, भ्रमाश्च उद्भाव्यन्ते इति अत्र चकारः बहु अद्भुतं विचित्रं प्रतीयते। यह चाद्वैतमेवेति, किन्तु वस्तुतः तु अद्वैतमेव इति पुरतः प्रतनिष्यते। अग्रे अस्य विस्तरः भविष्यति। अद्वैत एव कथम्? भ्रमम् उत्पाद्य तस्य अपनोदनं कुर्वाणः अपि परमेश्वरः प्रकाशात्मा अद्वैतम् एव।
आध्वशुद्ध्यादिकं द्वैतैर अनुपपत्तीति बाध्यते अध्वशुद्धये शुद्ध्यादिकं द्वैते अनुपपत्तीति बाध्यते अभेदेन विना नैतत् ननु भेदं विनापि किम् अध्वशुद्धादिकम् अद्वैते या अनुपपत्तयः सन्ति द्वैते अनुपपत्ति अध्वशुद्ध्यादिकं द्वैते अनुपपत्ति इति वक्ष्यते ये अध्वशुद्ध्यादिकं द्वैतेरनुपपत्ति इति वक्ष्यते अभेदेन विना नैतन्ननु भेद विनापि किम् अभेदेन विनापि अध्वशुद्ध्यादिकं द्वैते न अनुपपन्नम् विना नैतन्ननुभेदं विनापि किं सत्यं किन्तु द्वये तत्त्वे अच्छा पूर्ववादिना एवम् आशङ्क्यते अध्वशुद्ध्यादिकं द्वैते अनुपपत्तीति वक्ष्यते अभेदेन विना भवता अध्वशुद्धादिकं द्वैते पुरा अध्वशुद्ध्यादि ये दीक्षादिदाने यावत् शुद्धाध्वः तावत् द्वैतप्रतीतिः शुद्धाध्वनः अद्वैतप्रतीतिः इति पुरा प्रोक्तं कस्मिंश्चित् श्लोके तत् पुनः उपस्थाप्यते अभेदेन विना नैतन्ननु भेदं विनापि किम् तो एतत् अभेदेन विना तत् द्वैत अध्वशुद्धादिकं भवति ननु भेदं विनापि किं भेदं विनापि अध्वशुद्धिः और तत् सर्वं साधितुं शक्यते किम् सत्यं किन्तु द्वये तत्त्वे भेदोऽपि न युज्यते इदं हि तत्पराद्वैत भेदत्यागग्रहौ नयत् द्वैते सति अपि भेदः न युज्यते एवं सति अपि द्वये तत्त्वे भेदः न युज्यते किन्तु भेदः युज्यत एव द्वये तत्त्वे भेदः युज्यते इदं हि तत्पराद्वैत भेदत्यागग्रहौ नयत् यत्र भेदः न भवति त्यागः न भवति ग्रहः न भवति तद्भवति पराद्वैतं तत्पराद्वैतदृशा अत्र द्वितीयं यत् प्रोक्तम् आसीत् किं नमस्ते भवसम्भ्रान्त भ्रान्तिमुद्भाव्य भिन्दते नमस्ते भवसम्भ्रान्त भ्रान्तिमुद्भाव्य भिन्दते अस्य उत्तरार्धः निर्द्वन्द्वम् इति निर्द्वैतं प्रकटीक्रियते पदम् इह चाद्वैतमेव इति पुरतः प्रतिनिष्यते यत् पुरा प्रतिज्ञातं तत् एतावता साधितं यत् पराद्वैतं तदैव इदं हि पराद्वैतं यत् यत्र भेदः न भवति त्यागः न भवति ग्रहश्च न भवति भेदे तु विश्वभावानां स्वस्वभावव्यवस्थितेः अभेद इति शब्दोऽयं मन्ये भेदयते रसान् भेदपक्षे विश्वभावानां स्वस्वभावव्यवस्थितेः अभेद इति शब्दोऽयं मन्यते भेदयते रसान् तो भेदत्यागग्रहः न भवति भेदो हि नाम विश्वभावानां विश्वविकल्पानां स्वस्वभावव्यवस्थिते स्वस्वभावे व्यवस्थितानां विश्वविकल्पानां विश्वभावानाम् अभेद इति शब्दोऽयं मन्ये भेदयते रसान् ये रसानां ये भेदयते अभेद इति शब्दोऽयं मन्ये भेदयते रसान् तत्र भेदः तर्ह्येव आयाति विश्वभावानां भेदे सति स्वभावा अवस्थितिं स्वभावम् अपेक्षा अभेद एव अभेद शब्दः और विश्व विभावानां भिन्नतया यदि परमेश्वरः भिन्न रूपं बिभर्ति तत्र अभेद तत्र भेद रसानां भेदः तदलं प्रकृतं निरूप्यते परमेशः किल भेदकल्पनां प्रकटीकुरुते यथा तथा ननु कालोऽपि विजृम्भते तथा अत्र पुरा पुनः काल राग विद्या इत्यादि क्रमेण परमेश्वर प्रकाशात्मनि संकोचः अस्य परिच्छेदः कथं नायाति इत्यस्य पुनः एकवारम् अवलोकनं भवति तदलं प्रकृतं निरूप्यते एतावता यत् प्रसक्तानुप्रसक्तिरभूत् भेदः अभेदः प्रकृतं नाम परमेशः किल भेदकल्पनां प्रकटीकुरुते यथा तथा ननु कालोऽपि विजृम्भते तथा यदानीं परमेश्वरः सशिक्षोन्मुखः सन् भेदकल्पनां प्रकटीकुरुते तदानीं कालः अपि विजृम्भते न तथापि याति भिन्नतां परमार्थेन कदाचिदेव सः युगपथ्यसंविदात्मकः सुसंविदात्मा परमेश्वरः कालसंयोगेन संकुचितः न भवति भिन्नतां न आयाति स्वातन्त्र्याद् बहुधा प्रकाशते अत्र हेतुः
भेदेपि अभेदः शिवदृष्टिकारेण स्वप्रभावेण एव परमेश्वरः एवं भवति। गीतासु अपि पश्य मे योगमैश्वरम् इत्यादि रीत्या भवति। तत्र युक्तिः अपि दीयते, न तथापि भिन्नतां याति परमार्थेन कदाचिदेव सः युगपत् सहि संविदात्मकः। संविदात्मकः अर्थात युगपत् भेद कल्पनां आसादयन्नपि सः भिन्नतां न याति। कथं? स उभयथा स्वमहिम्नि अभिन्न अभेद रूपेण स्थितः अपि और प्रकृतं भेदकल्पनां प्रकटीकुर्वाणः अपि स प्रकाशात्मा परमेश्वरः संविदात्मकः, युगपत् संविदात्मकः। स्वातंत्र्यात् बहुधा प्रकाशते, स्वातंत्र्य शक्तिम् अवलंब्य बहुधा प्रकाशते, अर्थात संपूर्णं विश्व विकल्पाकारेण स्वयमेव विजृंभते। क्रमकाल विवर्जनाशयं युगपत् शब्दमिमं प्रयुज्यते। अत्र युगपत् इत्यस्य को अर्थः? युगपत् ही संविदात्मकः, काल क्रमकाल विवर्जनाशय। युगपत् नाम क्रमः, तत्र पौर्वापर्यः और कालक संकोचः। कस्मिंश्चित् काले पुराकाले आसीत्, इदानीम् अस्ति, अग्रे च भविष्यति, तत्सर्वं विवर्जनाय युगपत् इदं प्रयुज्यते। संविदात्मकः अस्माकं वेदान्ते संविदेशा स्वयं प्रभा इति उच्यते। ननुवित्थमेक घनभाव विमर्शसारे संवेदने तदहमेष करोमि चित्रः। जानामि वा तदपरेऽपि न मैत्रचैत्र्य प्राया विदध्युरथवापि कथं न विद्युः। एवमेव एक घन भाव विमर्शसारे संवेदिने यदहं चित्रं करोमि कल्पयामि, जानामि वा तदपरेऽपि न मैत्रचैत्र, तदपरः मैत्रचैत्र इत्यादि भेदः तत्र अहं न जानामि, प्राया विदध्युरथवापि कथं न विद्युः। प्राया मैत्रचैत्र प्राया विदध्युः अथवा अपि कथं न विद्युः। तो अहम जानामि मैत्रचैत्रादि प्रायाः विदध्युः अथवापि कथं न विद्युः। जानन्त्यपि न वा जानन्ति इत्येवस्य संगतिः लगते। अहो माया ग्रन्थिर्निबिडतम एषोऽत्र भवताम् इदं ब्रूमः स्वपरमिह नास्त्येकमभिधम्। अहं वेद्मीत्येषा घटतनुविशेषप्रकटता अर्थाश्चित्राकारा परमहसि भान्तीति कथितम्। यत्पुरा भासा भाति भासते इति उक्तं तत् किमस्ति? अहो माया ग्रन्थि निविडतम एषोऽत्र भवतां, यद्भवता वादिः वादिना यदाशंकितं माया ग्रन्थिः, ये भवतां माया ग्रन्थिरेव अत्र निविडं गहनं माया ग्रन्थिः भवति। प्रब्रूमः स्वपरमिह नास्ति एकमभिधं। स्वगत भेद और परगत भेदं नास्ति एकम अभिधम। तत्र इदं हि प्रब्रूमः स्वपरमिह नास्ति एकम अभिधम भेदवर्ज्यम। तत्र स्वगतम और परगतम भेदः अत्र नास्ति। नास्त्यविधम् अहं वेद्मि इत्येषा घटतनुविशेष प्रकटता अर्थाश्चित्राकाराः परमहसि भान्ति इति कथितम्। परमहसि परम प्रकाशे ये अहम वेदिमि इत्येषा घटतनु विशेष प्रकटता प्रथा चित्राकारा परमहसि एव भान्ति इत्येव कथितम्। तस्मात् घटं वेद्मि अहम् इत्ये अमुत्र भेदो न कश्चित् ननु मे घटोऽयं भातीति भेद प्रतिभानमस्ति नैतन्न तस्यैष शिवस्तथायम्। अहम घटं वेद्मि इत्यस्मिन् भेदो न कश्चित् ननु यदा ये अस्मिन् शिवदृष्टिकारेण ननु ज्ञानपरिच्छेद्यं, ज्ञानं हि नाम ज्ञेयपरिच्छेद्यं। तत्र ज्ञानं हि नाम ज्ञेयेन अभेदः। एक वृत्तिवादः भवति, वृत्तिव्यापी कश्चित् प्रक्रिया भवति। वृत्ति किं न्यायशास्त्रे व्याप्तिवादः। तस्माद् घटं वेद्मि अहमित्यमुत्र भेदो न कश्चित् ननु मे घटोऽयं भातीति भेद प्रतिभानमस्ति नैतन्न तस्यैष शिवस्तथायम्। यथा शिवस्य
अहम शिवं वेदिमि, शिवेन मम यथा घटेन मम भेदः नास्ति, तथैव शिवः तथैव शिवस्तथा अयं शिवः अपि प्रतिभानमस्ति, नैतन्न तस्यैष शिवः तथायम्। अत एव दैपायनमुख्यास्तेषु स्वशास्त्रेषु ममकारमेव मृत्युं खण्डनदायी ततः प्राहुः। द्वैपायन मुख्यातेषु स्वशास्त्रेषु द्वैपायन कृष्ण द्वैपायन एकस्मिंश्चित् पुराणादौ एवं वर्तते। द्विपदे बन्धमोक्षाय निर्ममेति ममेति वा, तो अन्यत्र ममकार एवं मृत्युम् इति प्रोक्तं। खण्डनदायित्वतः प्राहुः। तदेवं कालकलनोपाधिजातोपरागजा तदेत्यादि प्रतायन्ते परतत्त्वेऽपि संविदः। तदेवं कालकलनोपाधिजात उपरागजाः कालकलनया कालानन्तरं रागः जायते, तेन उपरागजाः तदित्यादि प्रतायन्ते परतत्त्वेऽपि संविदः। तत्र पूर्णैकरूपत्वात् सर्वं सर्वत्र चापि तत्, अन्यथा खण्डनायोगात् न पूर्णा पूर्णता भवेत्। तो एवं परतत्त्वेऽपि तत्सर्वं कालकलनया यत् कालकलना उपाधिना यः उपरागजाः यत्किमपि प्रतायन्ते विस्तीर्यन्ते, परतत्त्वेऽपि तत्र रूपत्वात् सर्वं सर्वत्र तत् निहितं भवति। अन्यथा खण्डनायोगात्, अन्यथा तत्र खण्डनायोगात्, तत्र खण्डनं तत्र अंशतः अवयवत्वात् खण्डनायोगात् पूर्णा पूर्णता भवेत्। पूर्णता नाम भविष्यति खण्डनायोगात् न पूर्णा पूर्णता भवेत्। खण्डनायोगात्, खण्डनस्य योगात् पूर्णा पूर्णता न भविष्यति। पूर्णैकरूपत्वं तर्हि एव भवति यतो हि उपाधिजात उपरागजन्या तदित्यादिना परतत्त्वेऽपि संविदि सर्वं प्रतान्यते विस्तीर्यन्ते प्रतायन्ते। ततः पूर्णतया सह भैरवधामनि पश्चात् पंचात्मकोऽयं शास्त्रार्थः शाम्भवः शक्त्यणुस्थितम्। ये पंचात्मकः शास्त्रार्थः ये भवति पंचावयवः, शाम्भवः शक्त्यणुस्थितम्। ततः पूर्णतया सह भैरवधामिनि पंचात्मकोऽयं शास्त्रार्थः, अयं पंचात्मकः शाम्भवः शास्त्रार्थः शाक्त्यणुस्थितं। शाक्त अणुः और शाम्भव इति अस्य स्थितिः यस्य शास्त्रस्य भवति, तादृशः शास्त्रः अत्र प्रवृत्तः। न्यकृत्येषा अपरा देवी स्वात्मनि उदरेच्य वर्तते, एत्थं च विशिश्रिक्षुः सन् भावान् विसृष्टतापदात् पूर्वमुच्छलितानन्द घनाम् अभजत स्थितिं। विसृष्टतापदे त्वेष विसर्गावेश भागवी रिक्ति भविष्यन्नानंद नयन घनया पूर्णया चिता। तावदानंद शक्त्यंश विसर्गावेश निर्भरः वर्तमान स्वशक्त्यौघ पूर्णश्चाभूत भविष्यति इति शक्तिरितीत्यात्म चित्र संवेदनात्मकः। एषा परा देवी स्वात्मनि एषा न्यकृत्य यत् पंचात्मकः शाम्भव शाक्ते अणुस्थितिं न्यकृत्य एषा परा देवी स्वात्मनि उदरेच्य वर्तते। आत्मनः उत्कर्षम् उदरिच्यते, आत्मनि एव उदरिच्यते। इत्थं स विसृक्षुः सन् भावान् विसृष्टतापदा। एवं सः प्रकाशात्मा परमेश्वरः विसृक्षुः सन् भावान् विसृष्टतापदात् पूर्वम् उच्छलितानंद घनाम् अभजत स्थितिं। विसृष्टतापदे त्वेष विसर्गावेश भागपि। तो उच्छलितानंद पूर्वम् उच्छलिता विसर्गात् पूर्वावस्थायां यदानीं यत् शक्तीनां ज्ञानेच्छा क्रिया इत्यादीनां परमेश्वरे एकरसतया अवस्थितिर आसीत् सुषुप्तोन्मेषात् पूर्वं। तत्पूर्वम् उच्छलितानंद घनाम् अभजत स्थितिम्। उच्छलिता आनंद घनां स्थितिम् अभजत। विसृष्टता पदे त्वेष विसर्गावेश भागपि रिक्ति भविष्यन्नानंद घनया पूर्णया चिता।
तवानंद शक्त्यंश विसर्गावेश निर्भर वर्तमान स्वशक्त्योघ पूर्णाश्चा भूत भविष्यति रिक्त शक्तिरिति त्र्यात्म चित्र संवेदनात्मकः तदासो देवदेव स्यात् विशिष्टरि परे स्फुटं ननु किं वर्तमानांशे संस्तो भूत भविष्यति किं नाम भवता ज्ञातं ते स्वतन्त्रेऽपि केचन वर्तमानावधेर्भूतं भविष्यच्च विभज्यते यत्र न विश्रान्तं तद्विभज्येत वै कुतः कथञ्चा अवधिभावः स्यात् वर्तमानस्य ते प्रति तयोरवधिमत्वं वा प्रत्यपि कथम अवधि तयोरवधिमत्वं वा तत्प्रत्यपि कथम भवेत् विश्वस्य विश्वमवधि तद्वद्वा जायते न किं तस्माद्भूतं भविष्यच्च वर्तमानाख्य संविधि रूढमेवेति तत्रैव यदि विश्रान्तिमावहेत् यदि चात्रैव निखिल कल्पना रश्मिमण्डलम् अविस्फार्य क्षणं तिष्ठेत् सन्निरुद्धजनस्थितिः निजस्थितिः तन्निजामृत विस्फार चमत्कारैक चरवणं लभते परमानंद सुधा संदोह वाहिनी यदा हि सूर्यरश्मौघ पूर्णा स्यात् चंद्रमा यदा तदा सूर्यकरान् भूयो यावत् न विससृक्षति तावत् स्वमंडला भोगे क्षणं विश्रांति सुस्थितः उन्तस्थित विश्वदेवांश तर्पणा पात्रमुच्यते एवं भाव प्रकाशार्ग मरीचि विजयांचिति स्वबोध चंद्रमहसि वर्तमाने हृदंतरे विश्रांतोन्तः स्थितोदार स्थिताः स्थिरोधार सुधासार सुंदरे सुधासार सुंदरे अंतस्वामृतपूरो वम्यते न बहिर्यतः ततैवान्तरेवासौ घूर्णमानः समुच्छलन् स्वान्तस्थ देवता चक्र तर्पण अहम विदात्मकः जायति उद्दाम्येतावत् स्वकरणक्रमः निरुद्धे रश्मिपटले विवाभावयोगतः न भूतं न भविष्यच्च वर्तमानाद् विभज्यते अविभागतयोर्यावत् तावत् का वर्तमानता भूतभावी स्वभावाभ्यां सा हि आति विभागितां तस्मिन् संविद अवधौ विश्रम्य तुटिमात्रकं कालग्रासपरो योगी जायते खेचरक्षणात् उक्तं हि भावभासो यः कालस्य कलनात्मकः। तो एतावता ये परमेश्वरी एतेषां स्वमहिम्नि यदानीं परमेश्वरः तिष्ठति यदानीं शिशिक्षोन्मेषात् पूर्वं यादृशः परमेश्वरः भवति तादृशे तत्र कालकलनाद्यतीतः पूर्णेपि अपूर्णे भाव तत्र विश्वविकल्परूपेण विसृष्टः अपि स्वतः पूर्णं भवति तादृशे पूर्णे यत्र कालादिविभागः भविष्य वर्तमान इत्यादि विभागः यत्र नास्ति तत्र यथा अविस्फार्य क्षणं तिष्ठेत् तत्र यदि चात्रैव निखिल कल्पना रश्मिमण्डलम् अविस्फार्य तत्र रश्मि कल्पना रश्मिमण्डलम् अविस्फार्य संगृह्य क्षणं तिष्ठेत् निरुद्ध निजस्थितिः स्वयं तिष्ठेत् तन्निजामृतविस्फार चमत्कारैक चर्वणां तदानीं स साधकः परमानंद सुधा संदोह वाहिनीं प्राप्नोति वाहिनीं नाडीं प्राप्नोति तथा ही सूर्यरश्मौघ पूर्णा स्यात् चंद्रमा यथा तदा सूर्यकरान् भूयो यावत् न विससृक्षति तावत् स्वमंडला भोगे क्षणं विश्रांति सुस्थितः तथा ही सूर्यरश्मिभिः चंद्रमा यदा पूर्णं भवति सूर्यरश्मिभिः एवं तत्र वर्तते कि अमायाम एका कला सूर्ये भवति और प्रतिपदम् आरभ्य पूर्णिमा पर्यन्तं सा एव कला सूर्यात् निर्गत्य तस्या एव कलाया विकासः भवति तदा सूर्यकरात् भूयो यावत् न विसशिक्षति तावत् स्वमंडला भोगे क्षणं विश्रांति सुस्थितः स्वमंडला भोगे क्षणं विश्रांतः सन् अंतस्थ विश्वदेवांश तर्पणा पात्रम् उच्यते तावत् तर्पणपात्रं यथा अर्घ्यपात्रं भवति
तो अंतस्थ विश्वदेवस्य यथा श्रीचक्रार्जने अर्जना सूर्य ये पात्रं निर्मीयते, किं पात्रं भवति, विशेषार्घ्यपात्रं, तत्र अग्निमण्डलं सूर्यमण्डलं चन्द्रमण्डलं भवति, चन्द्रमण्डलेपि एका तत्र चन्द्रशकलं दीयते। तो एवं बाह्यश्रीचक्राणां संविधिचक्रस्य तर्पणे यथा पात्रं भवति तद्वत् अन्तःस्थित विश्वदेवांश तर्पणापात्रं तावद् भवति। स्वमण्डला भोगे एक क्षणमात्रं यदा सुस्थितः विश्रान्तः सन् सः तर्पणापात्रं तावद् उच्यते। एवं भावप्रकाशार्घ मरीचि निचयाञ्चिते सबोधचन्द्रमसि वर्तमाने हृदये भावरूप प्रकाश अर्कस्य सूर्यस्य रश्मिसमूहेभ्यः यत् स्वबोधचन्द्रमायाः प्रकाशे हृदयन्तरे स्वबोधचन्द्रमायाः चन्द्रमसः प्रकाशे वर्तमाने विश्रान्तः यदानीं भवति तेन अन्तःस्थित उदारचित शुद्धार सारसुन्दरे अन्तस्थ स्वामृतापूरो वम्यते न बहिर्यथा। तावत् तस्य बहिर्वमनं नाम शुश्रूषा सृष्टिः। तथैवान्तरे वासो घूर्णमानः समुच्छलन् स्वान्तस्थदेवता चक्र तर्पणा अहं विदात्मकः। स्पष्टं भवति? जी स्वामी सर। जायते तावदुद्दाम्येत तावत् स्वकरणक्रमः चक्षुरादि इन्द्रियाणि कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि तावत् उद्दाम्येत, तावत् एतेषां निग्रहः कुर्यात्। निरुद्धे रश्मिपटले विभावाभावयोगे, रश्मिपटलं निरुध्य यदानीं रश्मिपटलं निरुध्यते तदानीं विभवाभावयो विभवस्य अभावादि योगेन रश्मिपटलस्य सूर्यचन्द्र इत्यादि रश्मीनां यदानीं निरोधः भवति तदानीं अकालकलितः आत्मानं जानाति। न भूतं न भविष्यच्च वर्तमानात् तद्भूत भविष्य वर्तमान विभागः तत्र न भवति। अविभागस्तयोर्यावत् तावत् का वर्तमानता, यावत् अविभागः तावत् यदि भूत भविष्यत् नास्ति वर्तमान अपि नास्ति। भूत भावी स्वभावाभ्यां सा हि भाति विभागितां तदस्मिन् संविद अवधौ विश्रम्य एक त्रुटिमात्रं तत्र विश्रम्य, अस्य विश्रामस्य नाम त्रुटिपातः इति शास्त्रान्तरे लिखितम्। कालग्रासपरो योगी त्रुटिमात्रः तु त्रुटिमात्रम् अपि तस्मिन् विश्रम्य संविद अवधौ तस्मिन् संविदि कालग्रासपरो योगी कालं ग्रसति। योगी कालं ग्रसति कालग्रासपरः स योगी क्षणात् खेचरः जायते। तो क्षणात् अपि भवति अत्र केवलं औपचारिकम्। एकस्मिन्नेव क्षणे स योगी खेचरः भवति। उक्तं हि भावाभासो यः काल कलनात्मकः स्वसंविद रश्मिसंस्फारो भावाभावः न चापरः तस्मात् स्वरश्मिसंसेद्य द्वाररुद्ध्वाध्वमण्डलः कालग्रासैकरसितो जायते खेचरः स्वयं तदक्तं परमेशेन तंत्रे श्री डामराविधे। ये डामर तंत्रे अस्य उपायः परमेश्वरेण प्रोक्तम् उक्तम् अस्ति। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं पटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् दष्टचतुष्कशनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराज सहितं तो काट दिया एकदम से चले गए। हाँ।